अष्टाशीतितमं दशकम् 88 श्रीसन्तानगोपालः। प्रागेवाचार्यपुत्रा हृतिनिशमनया स्वीयषट्सूनुवीक्षां काङ्क्षन्त्या मातुरुक्त्या सुतलभुवि बलिं प्राप्यतेनार्चितस्त्वं धातुशापाधिरण्यान्वित कशिपु भवान् शौरिजान् कंसभग्नान् आनीयैनान् प्रदर्श्य स्वपदमनयथाः पूर्वपुत्रान् मरीचेः। श्रुतदेव इति श्रुतं द्विजेन्द्रं बहुलाश्वं नृपतिं च भक्तिपूर्णं युगपत्वमनुग्रहीतु कामः मिथिलां प्रापिततापसैः समेतः। गच्छन् द्विमूर्तिरुभयोर्युगपन्निकेतम् एकेन भूरि विभवैः विहितोपचारः अन्येन तद्दिनभृतैश्च फलोदनाद्यैः तुल्यं प्रसेधितदधात च मुक्तिमाभ्याम्। भूयोऽथ द्वारवत्यां द्विजतनयमृतिं तत्प्रलापानपि त्वं को वा दैवं निरुन्ध्यात् इति किल कथयन् विश्ववोढाप्यसोढाः जिष्णोर्गर्वं विनेतुं त्वयि मनुजधिया कुण्ठितां चास्य बुद्धिं तत्त्वारूढां विधातुं परमतमपदप्रेक्षणेनेति मन्ये। नष्टा अष्टास्य पुत्राः पुनरपि तव तु पेक्षया कष्टवादः स्पष्टो जातो जनानाम् अथ तदवसरे द्वारकामारपार्थः मैत्र्या तत्रोषितोऽसौ नवमसुतमृतौ विप्रवर्यप्ररोदं श्रुत्वा चक्रे प्रतिज्ञाम् अनुपहृतः सुतः सन्निवेक्ष्ये कृशानुम्। माने सत्त्वामपृष्ट्वा द्विजनिलयगतो बाणजालैर्महास्त्रैः रुन्धानः सूतिगेहं पुनरपि सहसा दृष्टनष्टे कुमारे यां यामैन्द्रीं तथान्याः सुरवरनगरीर्विद्यया साध्य सद्याः मोघोद्योगः पतिष्यन् हुतभुजि भवता सस्मितं वारितोऽभूत्। सार्धं तेन प्रतीचीं दिशमतिजविना स्यन्दनेनाभियातो लोकालोकं व्यतीतः तिमिरभरमथो चक्रधाम्ना निरुन्धन् चक्रांशोक्लिष्टदृष्टिं स्थितमतविजयं पश्य पश्येति वारां पारे त्वं प्राददर्शः किमपि हि तमसां दूरदूरं पदन्ते। तत्रासीनं भुजङ्गाधिप शयनतले दिव्यभूषायुधाध्यैः आवीतं पीतचेलं प्रतिनवजलदश्यामलं श्रीमदङ्गं मूर्तीनामीशितारं परमिह तिसृणाम् एकमर्थं श्रुतीनां त्वामेव त्वं परात्मन् प्रियसखसहितो नेमितक्षेमरूपम्। युवां मामेव द्वौ अधिकविवृतान्तर्हिततया विभिन्नौ सन्द्रष्टुं स्वयमहमहर्षं द्विजसुतान् नयेतं द्रागेतान् इति खलु वितीर्णान् पुनरमून् द्विजायादायादाः प्रणुतमहिमा पाण्डुजनुषा। एवं नानाविहारैः जगदभिरमयन् वृष्णिवंशं प्रपुष्णन् ईजानो यज्ञभेदैः अतुलविहृतिभिः प्रीणयन्
पवित्राः भूभारक्षेपदम्भात् पदकमलजुषां मोक्षणायावतीर्णः पूर्णं ब्रह्मैव साक्षात् यदुषु मनुजता रूषितस्त्वं व्यलासीः प्रायेण द्वारवत्याम् अवृतदयितदा नारदस्त्वद्रसार्धः तस्माल्लेभे कदाचित् खलु सुकृतनिधिः त्वत्पिता तत्त्वबोधम् भक्तानामग्रयायी स च खलु मतिमान् उद्धवस्त्वत्त एव प्राप्तो विज्ञानसारं सखिलजनहिता याधुनास्ते बधर्याम् सोऽयं कृष्णावतारो जयति तव विभो यत्र सौहार्दभीति स्नेहद्वेषानुराग प्रभृतिभिरतुलैः आश्रमैर्योगभेदैः आर्तिं तीर्त्वा समस्ताम् अमृतपदमगुस् सर्वतः सर्वलोकाः सत्वं विश्वार्तिशान्त्यै पवनपुरपते भक्तिपूर्त्यै च भूयाः। ॐ श्री हरये नमः। सदा सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। नारायण अखिलगुरो भगवन् नमस्ते।